हरिः ओम्। संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवा भागं यथा पूर्वे संजानाना उपासते। आपत्सुरामा समरेषु भीम दानेषु कर्णश्च नयेषु कृष्ण भीष्म प्रतिज्ञा परिपालनेषु विक्रांत कार्येषु भवाञ्जनेय। नमो नमः। अहं गुजरात राज्यस्य देवभूमि द्वारिका जनपदस्य जामखंभालिया नगरस्य संस्कृतपुत्री ईशा शुक्लः सर्वेषां चरणौ प्रणमामि। हरियाणा संस्कृत अकादमी द्वारा आयोजित विश्वस्तरीय लघु बाल संस्कृत प्रतियोगितायां भवन्तः सर्वे संस्कृत प्रेमी लघु बालकाः भागवहनं कुर्वन्तु। प्रतियोगितायाम् आयुमर्यादा अस्ति 3 वर्षतः 8 वर्षपर्यन्तम्। प्रतियोगितायां प्रथमं तु प्रारम्भे स्वपरिचयं संस्कृते दत्त्वा अनन्तरं 2 श्लोकगानं कृत्वा वीडियो निर्मितं कृत्वा वीडियो संस्कृत अकादमी मध्ये प्रतियोगितायां प्रेषयन्तु। वीडियो निर्मितस्य एवं प्रेषणस्य अन्तिमदिनाङ्कः वर्तते जुलै मासस्य 20 दिनाङ्कः। एतत् प्रतियोगितायाः निर्देशकः अस्ति आदरणीय श्री डॉक्टर दिनेश शास्त्री महोदयः, हरियाणा संस्कृत अकादमी। अतः भवन्तः सर्वे आगच्छन्तु एवं संस्कृतस्य प्रचार प्रसारार्थे आयोजिता प्रतियोगितायां भवन्तः सर्वे लघुबालकाः भागवहनं कुर्वन्तु। अन्ते सर्वे आयोजकानां कृते अहं भूरि भूरि शुभेच्छा ददामि। जयतु संस्कृतं, जयतु भारतम्।